श्रावण शनिवार सेवे मध्य श्रवण श्री हनुमान स्तोत्र ओ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिरिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसांवरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधासिन्धुनिमग्नाय महीयसे अञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्योभयज्ञाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूत पिशाच वयहारिणे यातनाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसचातुर् सर्पवृश्चिकभिवृते महाबलाय वीराय चिरञ्जीवीन उद्धुते हारिणे वज्रदेहाय चोलङ्गितमहाये बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशोजयं मे देहि शत्रुनाशय नाशय स्वाश्रितानामभयदं य एवं हानि कुतो भवेत्तस्य सर्वत्र विजयी भवेत्